गजेन्द्रमोक्षस्तोत्र श्रीशुक उवाच। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मनि अनुशिक्षितं। गजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवम् यस्वात्मनीदं निजमाययार्पितं क्वचित् विभान्तं क्व च तत्तिरोहितम् अविद्धदृक्साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृतस्नशो लोकेषु कालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे अभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुः जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटस्याकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गाः मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्नुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये रूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदूराय मनसश्चेतसाम् अपि सतत्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय गूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानगणाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्तिदुष्मपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि मातृप्रपन्न पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृश्ये भगवते बृहते नमस्ते आत्मात्मजातगृहवित्तजनेषु सक्तै दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामाः भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करौतु मे दद्वरदयो विमोचनम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः
अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्मम् इवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराश्चरः नामरूपविभेदेन अलगव्याश्च कलया कृतः यथार्चिषोऽग्ने सवितुः गभस्तयो निर्यान्ति संयान्त्यसकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिः मनस्खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो नुपमा न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमियामुया किम् अन्तर्बहिश्चावृतये भयोऽन्या इच्छामि कालेन न यस्य विप्लवः तस्मात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वम् अविश्वं विश्ववेदसं विश्वात्मानम् अजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरञ्जितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं असह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दूरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रम् उपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नैते यदोपसृक्पुनिरखिलात्मकत्वात् तत्राखिलात्मरमयो हरिराविरासीत् तं तदवदार्तम् उपलक्ष्य जगन्निवासः स्तोत्रं निशम्य दिविजैः स संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानः चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरस्यूरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं कौपात चक्रम् उत्क्षिप्य साम्बूजकरं गिरिमाह कृच्छ्रात् नारायणाखिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशुः सरसः कृपया योज्जहार ग्राहाद्विपाटीमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दोस्त्रियाणाम् योऽसौ ग्राहः स वै सद्यः परमाश्चर्यरुपद्रुक् मुक्तो देवलशापेन भूगन्धर्वसत्तमः सोऽनुकम्पितम् ईशेन परिक्रम्य प्रणम्यतं लोकस्य पश्यतो लोकं स्वमदान्मुक्तकिल्बिषः गजेन्द्रो भगवत्स्पर्शात् विमुक्तो ज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतवासाश्चतुर्भुजः एवं विमोक्ष्य गजयुथपमजनाभः तेनापि पार्षदगतिगमितेन युक्तः गन्धर्वसिद्धविबुधै उपगीयमान कर्माद्भूतं स्वभवनं गरुडासनो अगात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे गजेन्द्रमोक्षणं तृतीयोऽध्यायः